ॐ प्रण इन्दो महेतन ऊर्मिन्न बिभ्रादर्शसि अभिदेवां अजास्याः मती जुष्टो धिजाहितः सोमो अहिन्वे परावती विप्रस्य धाराया कविः अयं देवेषु जागृ विसृत एति पवित्रः सोमो अजाति विचर्षणिः सनः पवस्पवा जयुश्चक्राणश्चारु मध्वरम् बर्हिष्माम् आविवासति स नो भगाय वायवे विप्रावीरः सदा वृधः सोमो देवेष्वायामत् स नो अद्यवसुत्तये क्रतु विद्गातु वित्तामह वाजं जेषिश्रवो बृहत् सपावस्वमदायकनृचक्षा देववीतये इन्दविन्द्राय पीतये स नो अर्षाभिदूत्या अन्त्वमिन्द्राय तोषसे देवान् सखिभ्य आवरम् उत त्वामारुणं वयं गोभिरञ्ज्मो मदायकम् विनो राजे दुरो वृधि अत्यू पवित्रामक्रमीद्वाजीधुरन्नयामानि इन्दुर्देवेषु पत्यते समी सखायो अस्मरन्वने क्रीळन्तमत्याविम् इन्दुन्नावानुषताम् तया आपवस्वधाराया यया पीतो विचक्षासे इन्दो स्तोत्रे सुवीर्यम् असृग्रन्देव वीतयेत्या सहकृत्या इव क्षरन्तः पर्वता वृधाः परिष्कृता स इन्दा वो जोषे एव पित्र्यावती वायुं सोमा असृक्षत एते सोमा स इन्दा वः प्रयस्वन्तश्च मूसुताः इन्द्रं वर्धन्ति कर्माभिः आधावता सुहस्त्यः शुक्रा गृभ्णीतमन्थिना गोभिश्रीणीतमत्सरम् सपावस्वधनञ्जय प्रयन्ता राधा सोमः अस्मभ्यं सोमगातु वित् एतं रोजन्ति मर्ज्यं पवामानन्दसक्षिपाः इन्द्राय मत्सरं मदम् अया सोमः सुकृत्यया महश्चेदभ्यावर्धत मन्दान उद्वृषायते कृतानीदस्य कर्त्वा चेतन्ते दस्युतर्हाणान् ऋणा च धृष्णुश्चायते आत् सोमा इन्द्रियोरसो वज्रः सहस्रसा भूवत् उक्थं यदस्य जायते स्वयं कविर्वेधर्तरि विप्राय रत्नामिच्छति यदि मर्मृज्यते धियाः शिशासतूरहीणां वाजेश्वर्वातामिव भरेषु जिज्ञुषामसि
tantva anrumna nibibhratam sadhasthe eshu maho divah charum sukrutyaye mahe samrupta drishnu mukhyam mahamahivratam madam shatam puro rukshanim atastva rajim abhiraja anam sukrato divah suparno avyathir bharat vishvasma itsvar drushe sadha aranam rajasturam gopamrutasya virbharat adha ahinvana indriyanjyayo mahitvama anashe abhishtikrutvicharshanihi pavasva vrishtimasu nopamurmin divaspari ayakshma bruhatirishaha taya apavasva dharayaya yagava ihagaman janya asa upano gruham ghritam pavasva dharaya yajneshu deva vitamaha asmabhyam vrishtimapava sana urjevya avyayam pavitran dhavadharaya deva sashrunavanhikam pavamano asishya tatrakshaam sya pajanghanat pratnavadrochayan ruchaham utte sushma asa irate sindho rur meri vasvanah panasya chodaya pavim prasaveta udi irate tisro vacho omakhasyuvaham yadavya eshi sanavi avyovare paripriyam harim hinvantyadribhihi pavamanam madhuschutam apavasvamadintama pavitran dharaya kave arkasya yoni masadam sapavasvamadintama gobhiranjano aktubhihi indavindraya pitaye adharyo adribhissutam somam pavitra asruja mihindraya patave divah piyushamuttamam somam indraya vajrine sunota madhumattamam tavatya indo andhaso deva madhorvyashnate pavamanasya marutah pamhiso oma vardhayan suto mada ajabhurnaye vrushan stotara mutaye abhyarsha vichakshana pavitran dharaya sutah abhivaja mutashravah paridyukshas sanadra jirbharadvajan no andhasa tubano arsha pavitra tava pratne bhiradva bhiravyo vare paripriyaha sahasradharo jatana charurnayastami inkhajendo nadana minkhaya badhair badhasna vinkhaya nisushma mindavesham puruhuta jananam yo asmam adideshati satanna inda utibhis sahasram vasuchinam pavasvamam hayatrajihi utte sushma aso asthurakshobhindanto adrivah
नुदस्वयाः परिस्पृधाः अयानि जग्भिरोजासारथसङ्गे धने एहिते स्तवा अभिभ्युषा हृदा अस्य व्रतानि नाधृषे पवामानस्य दूढ्या ऋजयस्त्वा आपृतन्यति तं हिन्वन्ति मदच्युतं हरिन्नदीषु वाजिनम् हिन्दुमिन्द्राय मत्सरम् अस्य प्रत्नामनुद्युतं शुक्रन्दो दुह्रे अह्रायः रजः सहस्रसा मृषिम् अयम् सूर्या इवोपदृगजम् सरांसि धावति सप्त प्रवत आदिवम् अयम् विश्वानि तिष्ठति पुनानो भुवानोपरि सोमो देवो न सूर्याः परिणो देववीतये वाजाम् अर्षसि गोमातः पुनान इन्दविन्द्रयुः यवै यवन्नो अन्धासा पुष्टम् पुष्टम् परिस्रव सोम विश्वा च सौभागा इन्दो यथा तवस्तवो यथा आते जातमन्धासः निबर्हिषि प्रिये सादः उतनो गोविदश्वविद्पवस्व सोमान्धासा मक्षूता मेभिरहाभिः यो जिनाति न जीयाते हन्ति शत्रुमभीत्या सपावस्प सहस्रजित् परिसोमा ऋतम् बृहदाशुः पवित्रे अर्षति विघ्नम् रक्षांसि देवजुः यत्सोमो वाजमर्षाति शतम् धारा अपस्युवाः इन्द्रस्य सख्यमा विशन् अभित्वा योषाणो दशा जारन्न कन्या आनूषता मृज्यसे सोमसातये त्वमिन्द्राय विष्णावे स्वादुरिन्दो परिस्रव नृन् स्तोतृन् पाह्यम्हासः प्रते धारा असश्चतो दिवो नयन्ति भृष्टजाः अच्छावाजम् सहस्रिणम् अभिप्रियाणि काव्या विश्वाचक्षाणो अर्षति हरिस्तुञ्जान आयुधा समर्मृजान आयुभिर्भोराजे एव सुव्रतः श्येनो न वंसोषीदति स नो विश्वा दिवो वसूतो पृथिव्या अधि पुनान इन्दवाभारा तरत्समन्दिधावति धारा सुतस्यान्धासः तरत्समन्दिधावति उस्रावे दवसूनाम् मर्तस्य देव्यवासः तरत्समन्दिधावति ध्वस्रयोः पुरुषन्त्योरासहस्राणि दद्महे तरत्समन्दिधावति आययोस्त्रिंशतन्तना सहस्राणि च दद्महे तरत्समन्दिधावति पवस्व गोजिदश्वजिद्विश्वजित्सोमरण्यजित् प्रजावद्रत्नमाभार पवस्वाद्भ्यो अदाभ्यः पवस्पौषाधीभ्यः पवस्वधिषणाभ्यः वंसो ओमपवामानो विश्वानि दुरितातार कविः सीदनि बर्हिषि
pavamanasparvido jayamano bhavo mahan indo vishvaang abhidasi praga ayatrena gayata pavamanam vicharshanim indum sahasra chakshasam tantva sahasra chakshasamatho sahasra bharnasam ativarama pavishuhu ativaran pavamano asishyadat kalashaang abhidhavati indrasya harya avishan indrasya somaradha se shampavasva vicharshane prajavadreta abhara aya viti parisravayasta indo madeshva avahannavatirnava purasadya itthadhije divo odasaya shambaram adhatyan turvashayyadum parino ashvamashva vidgomadindo hiranyavat kshara sahasrinirishah pavamanasyate vayam pavitram abhyundatah sakhitvama vrunimahe yete pavitra murmayo bhiksharanti dharaja te bhirnasoma mrulaya sanaf punana abhara rajim viravati misham ishanasoma visvataha eta mutyanda sakshipo mrujanti sindhu mataram sama aditye bhi rakhyata samindre eunota vajuna asuta eti pavitra a samsuryasya rashmi bhi sano bhaga aya vajave pushne pavasva madhumane charur mitre varune cha ucchate jatamandhaso divishadhum yadade ugram sharma mahishravaha ena vishvaan yarya adyumnani manushanam sisha asanto vanamahe sana indra aya yajya ve varunaya marudhyaha paribho vitparisrava uposhu jatam apturango bhirbhangam parishkrutam indun deva aya sishuhu tamitvardhantu nogiro vatsam samshishvaririva ya indrasya hrudam sanihi arshanasva mashangave dhukshasva pipyushimisham vardha samudra mukthyam pavamano ajijanad divaschitrannatan yatum jyotirvaishva naram brahat pavamanasya teraso mado rajannaduchunah vivaramavyamarshati pavamanarasastavadakshomirajatidyuman jyotirvishvam svardrushe yaste madobare enyastena apavasvandhasa devaviragasham saha jagnir vrutrama mitriyam sas nirvajan dive dive gosha u ashvasa asi sammishlo arusho bhavasu pastha bhinna dhenu bhihi sidan cheno najo nima sapavasvaja abhithendram vrutraja hantave vrivamsam mahirapaha
सुवीरा सो भजन्धना जयेमसो ममीढ्वः पुनानो वर्धनो गिराः पोता सस्तवाबासास्यामवन्वन्ता अमुराः सोमव्रतेषु जागृहि अपघ्नन् पावते मृधोपसोमो अरावणः गच्छन्निन्द्रस्य निष्कृतम् महो नो राज आभारपवामानजहि मृधाः रास्वेन्दो वीरवद्यशाः नत्वा शतम् च नः कृतो राधो दित्सन्तमामीनन् यत्पो नानो माखस्य से पवस्वेन्दो वृषा सुतः कृधीनो यशसो जने विश्व अपद्विषो ओजहि अस्याते सख्ये भजन्तवेन्दोद्युम्न उत्तमे सा सह्यामावृतन्यतः याते भीमान्यायुधा तिग्मानि सन्ति धूर्वाणे रक्षा समस्य नो निदः एते आसृग्रमिन्दावस्थिरः पवित्रामाशवाः विश्वान्यभिसौभागा विघ्नन्तो दुरिता पुरुषुगातो काया वाजिनाः तना कृण्वन्तो अर्वाते कृण्वन्तो परिभोगवेभ्यर्षन्ति सुष्टुतिम् इळामस्मभ्यम् संयतम् असाव्यं शुर्मदा यात्सु दक्षो गिरिष्ठाः श्येनो न यो निमासादत् शुभ्रमन्धो देववातमप्सु धूतो नृभिः सुतः स्वदन्ति गावः पयोभिः आदिमश्वन्महे तारोषु शुभन्नमृताय मद्भोरसं सधमादे यास्ते धारा मधुश्च्युतो सृग्रमिन्द ऊतये ताभिः पवित्रमासादः सो हर्षेन्द्राय पीतये तिरोरोमाण्यव्यया सीदन्यो नावनेष्वान् त्वमिन्दो परिस्रवस्वादिष्ठो अङ्गीरोभ्यः वरिवो विघृतम् पजाः अयम् विचर्षणिर्हितः पवामानः स चेतति हिन्वान आप्यम् बृहत् एष वृषा वृषव्रतः पवामानो अशस्तिः करद्वसूनिदाशुषे आपावस्वसहस्रिणम् रजिङ्गोमन्तमश्विनम् पुरुश्चन्द्रम् पुरुःस्पृहम् एषस्य परिषिच्यते मर्मृज्यमान आयुभिः उरुगायः कविक्रातुः सहस्रोतिशतामाघो विमानो रजासः कविः इन्द्राय पवते मदाः हीरा जात इह स्तुत इन्दुरिन्द्राय धीयते वीर्यो नावसतावीव पवामानः सुतो नृभिः सोमो वाजामि वासरत् चमूषु शक्मानासदम् तन्त्रे पृष्ठे त्रिबन्धुरे रथे युञ्जन्ति जातावे ऋषीणाम् सप्तधीतिभिः तंसो तारोधनस्पृतामाशुम् वाजाय जातावे हरिम् हिनोत वाजिनम्
Abhishan kalasham suto vishva arshan nabhishrijaha Suro nagoshu tishthati Ata indomada ayakampayo duhantyayavaha Deva devebhyo madhu Anasomam pavitra asrujata madhu mattamam Devebhyo devashruttamam Ete soma asrukshata grunana shravase mahe Madintamasya dharaya Abhigavya anibitaje nrumna punano arshasi Sanatva ajav parisravan Utano goma tirisho vishva arsha parishtubhaha Grunano jamadagnina Pavasva vacho agrijasoma citrabhi rutibhihi Abhivishva anikavya Tvamsa mudriya apo griyo vacha irayan Pavasva vishva mejaya Tubhye ma bhuvana kave mahimne so matasthire Tubhya marshanti sindhavaha Prate divona vrishta yodhara ayantya saschataha Abhishukramu pastiram Indrayendum punitano grandaksha ajasadhanam Ishanam bhitira adhasam Pavamana rutah kavisomah pavitramasadat Dathat stotre suviryam Apavasva sahasrinam rajim soma suviryam Asme shravam sidharayam Ishamurjan chapinvasa indra ayamat sarintamaha Chamushva nishi edasi Suta indra ajavishna veso mah kalashe e aksharat Madhumang astu bhajave e Ete asrugrama shavo trihvara amsi babhravaha Soma rutasya dharaya Indram vardhanto apturah krunvanto vishvamaryam Apagnanto araabnaha Suta anusvamarajo vyarshanti babhravaha Indram gacchanta indavaha Ayapavasvadharaya yaya suryamaro ochayaha Hinvano manushirapaha Ayukta sura eta shampava mano manavadhi Antarikshena jatave Utatya harito dasha suro ayukta jatave Indurindra iti bruvan Parito vayave sutangira indra ajamatsaram Avyovare shusinchata Pavamana vidarayum asmabhyam soma dushtaram Yodunaso vanushyata Abhyarsha sahasrinam rajingo mantam ashvinam Abhivaja mutashravaha Somo devo nasuryo tribhispavate sutaha Dadhanah kalasherasam Ete dhamanyarya shukra rutasya dharaya Vajango mantam aksharan
सुता इन्द्राय वज्रिणे सोमा आसोदध्या आशिरः पवित्रमत्यक्षरन् प्रसो मम धूमत्तमो राजे अर्ष पवित्र आ मदो यो देववीतामह तमी मृजन्त्याय भो हरिन्नदीषु भाजिनम् इन्दुमिन्द्राय मत्सरम् आपावस्वहिरण्यवदश्वा आवत्सोम वीरवात् वाजङ्गोमन्तमाभार परिवाजेन वा आजयुमव्योबारेषु सिञ्चत इन्द्राय मधुमत्तमम् कविम् रोजन्ति मर्जयन्धीभिर्विप्रा अवस्यवाः वृषाकनिक्रदर्शति वृषाणन्धीभिरप्तुरम् सोमामृतस्य धाराय मतीविप्राः समस्मरन् भवस्मदेवायुषगिन्द्रम् गच्छतु ते मदाः वायुमारोहधर्माणाम् पवामाननितो ओषसे रजिम् सोमश्रवाय्यम् प्रियः सामुद्रमावेश अपघ्नन् पावसे मृधः क्रतुवित्सो ममत्सरः नुदस्वादे एव युञ्जनम् पवामाना असृक्षत सोमा शुक्रास इन्दावः अभिविश्वा निकाव्या पवामाना स आशवः शुभ्रा असृग्रमिन्दावः नन्तो विश्वा अपद्विषाः पवामाना दिवस्पर्यन्तरिक्षादसृक्षत पृथिव्या अधिसानावि नानस्सो मधारयेन्दो विश्वा अपसृधाः जहि रक्षांसि सुक्रतो अपघ्नन्त्सो मरक्षसोऽभ्यर्षकनिक्रदत् द्युमन्तम् सुष्मामुत्तमम् अस्मे वसू निधारय सोमा दिव्यानि पार्थिवा इन्दो विश्वा निवार्या वृषा सोमद्युमाङ्कासि वृषा देववृषौ व्रतः वृषा धर्माणि दधिषे वृष्णस्ते वृष्ण्यं शवो वृषावनम् वृषामदाः सत्यम् वृषन् वृषेदासि अश्वो न चक्रदो वृषा सङ्गा इन्दो समर्वातः विनो राजे दुरो वृधि असृक्षत प्रभाजिनो गव्या सोमासो अश्वया शुक्रासो वीरया शवाः शुम्भवा ना ऋताजुभिर्मृज्यमा नागभस्त्योः पवन्ते वारे अव्यये ते विश्वा दाशुषे वसु सोमा दिव्यानि पार्थिवा पवन्तामान्तरिक्ष्या पवामानस्य विश्वभित्प्रते सर्गा असृक्षत सूर्यस्येव नरश्मजाः केतुम् कृण्वन् दिवस्परिविश्वा रूपाभ्यर्षसि समुद्रः सोमपिन्वसे हिम्बानो वाचामिष्यसि पवामानविधर्मणि क्रान् देवो न सूर्याः इन्दुः पविष्टचेतानः प्रियः कावीनाम् मती सृजदश्वम् रथीरीव ऊर्मिर्यस्ते पवित्र आदे भावीः पर्यक्षारत् सीदन् ऋतस्य योनिमा
सनो अर्ष पवित्र आमदो यो देव वीतामह इन्दविन्द्राय पीतये इषेपावस्वधाराय मृज्यमानो मनीषिभिः इन्दो रुचाभिगाईः नानो वरीव स्पृध्योर्जञ्जनाय गिर्वणः हरे सृजान आशिरम् पुनानो देववीतय इन्द्रस्य याहि निष्कृतम् द्युतानो बाजिभिर्यतः प्रहिन्वाना स इन्दवोच्छा समुद्रमाशवाः धिया जूता आसृक्षत मर्मृजाना स आयवो वृथा समुद्रमिन्दावः अग्मन्मृतस्य योनिमा परीणो यस्मजुर्विश्वावसून्यो जासा पाहि नः शर्मा वीरवात् मिमातिवह्निरेताशः पदयो जानरुक्वाभिः प्रयत्सा मुद्र आहीतः आयद्योनिम् हिरण्ययामाशुरृतस्य सीदाति जहात्यप्राचेतसः अभिवेनानुषते यक्षन्ति प्रचेतसः मज्जन्त्यविचेतसः इन्द्रायेन्दो मरुत्वा ते पवस्वमधूमत्तमः ऋतस्य योनिमासदम् विप्रावचोविदः परिष्कृण्वन्ति वेधसाः सन्तामृजन्त्याजवाः प्रसन्ते मित्रो अर्यमापिबन्ति वरुणः कवे प्रवामानस्य मरुताः प्रमंसोमविपश्चितम् पुनानो वाचामिष्यसि इन्दो सहस्राभर्णसम् हुतो सहस्राभर्णसं वाचम् सोममखस्युवम् पुनान इन्दवाभार पुनान इन्दवेषाम् पुरुहूतजनानाम् प्रियः सामुद्रमावेशाम् दविद्युतत्या रुचापारिष्टो भन्त्या कृपा सोमा शुक्रागवा शिरः किम्बानो हेतृभिर्यत आवाजम् भाग्यक्रमीत् सीदन्तो मनुषो यथा रुधक्सो मस्वस्तये संजग्मानो दिवः कविः पवस्वसूर्यो दृशे ॐ हिन्वन्ति सूरमुस्राजस्वसारो जामजस्पतिम् महामिन्दुम् महीयुवाः पवामानरुचारुचा देवो देवेभ्यस्परी विश्वावसून्यावीशा आपावमानसुष्टुतिम् वृष्टिम् देवेभ्यो दुवाः इषेपावस्वसंयतम् वृषाह्यसि भानुना आद्युमन्तम् त्वा हवामहे पवामानस्वाध्याः आपावस्व सुवीर्यम् मन्दामानस्वायुध इहोऽश्विन्दवागाहि यदद्भिः पारिषिच्यसे मृज्यमानो गभस्त्योः दृणा सधस्थामश्नुषे प्रसोमाय व्यश्ववत्पवामानाय गायत महे सहस्राचक्षसे यस्य वर्णम् मधुश्च्युतम् हरिम् हिन्वन्त्यत्रिभिः
इन्दुमिन्द्राय पीतये तस्याते वाजिनो वयं विश्वाधनानि जिज्ञुषाः सखित्वमावृणीमहे वृषा आपवस्वधाराया मरुत्वा ते च मत्सरः विश्वादधा न ओजासा तन्त्वा आधर्ता रामोऽण्यो ओः पवामानस्वर्दृशम् हिन्वे वाजेषु वाजिनम् अया चित्तो विपानजा हरिः पवस्वधाराया युजम् वाजेषु चोदया आना इन्दो महीमिषम् पवस्व विश्वदर्शतः अस्मभ्यम् सोमगातिवित् आकलशा अनुषतेन्दोधारा अभिरोजासा एन्द्रस्य पीतये विशा यस्या ते मद्यम् रसन्ति प्रन्दुहन्त्यद्रिभिः सपावस्वाभिमातिहा राजा मेधाभिरीयते पवामानो मनावधि अन्तरिक्षेण जाता वे आना इन्दो शतग्विनङ्गवाम् पोषम् स्वश्व्यम् वः भगत्ति मूतये आनः सोमसहोजुवो रूपन्नवर्चासे भर सुष्माणो देववीतये अर्षा सोमद्युमत्तामो भिद्रोणा निरोरुवत् सीदञ्च्येनो नयो निमा अप्सा इन्द्राय भाजभे वरुणाय मरुध्याः सोमो अर्षति विष्णावे इषन्तोकायानो दधादस्मभ्यम् सोम विश्वताः आपावस्वसहस्रिणम् ये सोमासः परावति ये अर्वावति सुन्विरे ये वादशर्यणावाति य आर्जिकेषु कृत्वा सुये मध्ये पस्त्यानाम् ये वाजनेषु पञ्चसु तेनो वृष्टिम् दिवः परिपवन्तामासुवीर्यम् सुवाना देवास इन्दावः पवाते हर्यतो हरिर्गृणानो जमदग्निना हिन्वानो गोरधित्वचि प्रशुक्रासो वजोजुवो हिन्वानासो न सप्तायः श्रीणाना अप्सुमृञ्जत तन्त्वा सुतेष्वाभुवो हिन्विरे देवतातये सपावस्वानया रुचा आते दक्षम् मयोभुवम् वह्नि मद्या वृणीमहे पान्तमापूरुस्पृहम् आमन्द्रमावरेण्यमाविप्रमामानीषिणम् पान्तमापूरुस्पृहम् आरयिमासु चेतुनमासु क्रतो तनूष्वा पान्तमापूरुस्पृहम् पवस्व विश्वचर्षणेऽभि विश्वानि काव्या सखा सखिभ्य ईड्याः ताभ्याम् विश्वस्य राजसि ये पावमानधामानि प्रतीचि सोमतस्थतुः परिधामानि यानि ते त्वम् सोमासि विश्वताः पवामान ऋतुभिः कवे पवस्व जनयन्निशोभि विश्वानिवार्या
सखा सखिभ्य ऊतये तवा शुक्रासो अर्चयो दिवस पृष्ठे वितन्वते पवित्रं सोमधावाभिः तवे मे सप्तसिन्धावः प्रशिषं सोमसिस्रते तुभ्यं धावन्ति धेनवाः प्रसो वया हि धाराया सुत इन्द्राय मत्सरः दधानो अक्षीतिश्रवाः समुत्वाधिभिरस्मरन्हिन्वति सप्तजामयाः विप्राभाजा विवस्वातः मृजन्ति त्वा समग्रुवो ये जीरावधिष्वणि रेभो यदज्य सेवने पवामानस्य ते कवे वाजिन्सर्गा असृक्षत अर्वन्तो न श्रावस्य वाः अच्छाकोशं मधुश्चुतमसृग्रं वारे अव्यये अवा वसन्तधीतजाः अच्छा समुद्रमिन्धवोस्तङ्गावो न धेनवाः अग्मन्ऋतस्य योनिमा प्रण इन्दो महेरण आपो अर्षन्ति सिन्धावः यद्वोभिर्वासयिष्यसे अस्या ते सख्ये वयमियक्षन्तस्त्वोताजः इन्दो सखित्वमश्मसि आपावस्वगविष्टये महे सोमनृचक्षासे ऐन्द्रस्य जठरे विशा महाँ आशिषो मज्येष्ठ उग्राणामिन्द ओजिष्ठः युद्धासञ्छस्मज्जिगेथ य उग्रेभ्यश्चिरोजीयाञ्छूरेभ्यश्चिच्छूरातरः भूरिदाभ्यश्चिन्मंहीयान् त्वं सोमसूर एष स्तोकस्य साता तनूनाम् वृणीमहे सख्याया वृणीमहे युज्याय अग्न आयूंषि पवस आसुवोर्जमिषञ्चनः आरे बाधस्वदुच्छुना अग्निरर्षिः पवामानः पाञ्चजन्यः पुरोहितः तमीमहे महागयम् अग्ने पवस्वस्वपा अस्मे वर्चस्वीर्यम् दधद्रयिम् महिपोषम् पवामानो अतिश्रिधोऽभ्यर्षति सुष्टुतिम् सूरो न विश्वदर्शतः समर्मृजान आयुभिः प्रजस्वान् प्रजासेहितः इन्दुरत्यो विचक्षणः पवामानहृतम् बृहच्छुक्रम् ज्योतिरजीजनत् कृष्णातमांसि जङ्घानत् पवामानश्च जङ्घ्नातो हरेश्चन्द्रा आसृक्षत जीरा आजिरसोचिषः पवामानो रथीतामः शुभ्रेभिः शुभ्रशस्तमः हरिश्चन्द्रो मरुद्गाणः पवामानो व्यश्नवद्रश्मिभिर्वाजसातामः दधत्स्तोत्रे सुवीर्यम् प्रसोभान इन्दो रक्षाः पवित्रमद्यव्ययम् पुनान इन्दुरिन्द्रमाम् एष सोमो अधित्वचिगवाम् क्रीडत्यद्रीभिः इन्द्रम् मदायजोऽहूवत् यस्याते द्युम्नवत्पजः पवामानाभृतम् दिवः तेनानो मृळजीवसे
त्वं सो मासिधारजुर्मन्द्र ओजिष्ठो अध्वरे पवस्वमं हयद्राजिः त्वं सुतो नृमादानो दधन्वान्मत्सरिन्तामह इन्द्राय सूरिरन्धसा त्वं सुष्वाणो अद्रिभिरभ्यर्षकनिक्रदत् द्युमन्तं सुष्मामुत्तमम् इन्दुर्हिन्वानो अर्षति तिरोवाराण्यव्यया हरिर्वाजामचिक्रदत् इन्दो व्यव्यामर्षसि विश्रवांसि विसौभागा विवाजान् सोमगो मातः आना इन्दो शतग्विनम् रजिङ्गोमन्तमश्विनम् धरा सोमसहस्रिणम् पवामाना स इन्दावस्तिरः पवित्रामाशवाः इन्द्रय्या मेभिराशत ककुहः सोम्योरस इन्दुरिन्द्राय पूर्व्यः आयुः पावत आयवे हिन्वन्ति सूरमुस्रायः पवामानम् मधुश्च्युतम् अभिगिरा समस्वरन् अवितानो अजाश्वः पूषा यामानि यामनि आभक्षत्कन्या आसुनः अयम् सोमः कपर्दिने घृतन्न पावते मधु आभक्षत्कन्या आसुनः अयन्ता आघृणे सुतो घृतन्न पावते शुचि आभक्षत्कन्या आसुनः वाचो जन्तुः कावीनाम् पवस्व सोमधाराय देवेषु रत्नधा आसीत् आकलशेषु धावति श्येनो मर्म विगाहते अभिद्रोणाकनिक्रदत् परिप्रसो मते रसो सर्जिकलशे सुतः श्येनो न तक्तो अर्षति पवस्व सोम मन्दजन्निन्द्रायमधूमत्तमः असृग्रन् देववीतये वाजयन्तो रथा इव ते सुतासो मदिन्तामाः शुक्रा वायुमासृक्षता ग्राव्णा तुन्नो अभिष्टोतः पवित्रम् सोमगच्छसि दधत्स्तोत्रे सुवीर्यम् एष तुन्नो अभिष्टोतः पवित्रमतिगाहते रक्षोहावारामव्ययम् यदन्ति यच्चादूरके भयम् विन्दति मामिह पवामानवितज्जाहि पवामानस्वो अद्य नः पवित्रेण विचर्षणिः यः पोता स पूनातु नः यत्ते पवित्रामर्चिष्यग्ने वितातमन्तरा ब्रह्मतेनापुनीहिनः यत्ते पवित्रामर्चिवदग्ने तेनापुनीहिनः ब्रह्म स वैः पूनीहिनः उभाभ्याम् देवसवितः पवित्रेण सवेना च माम् पूनीहि विश्वताः त्रिभिष्मन्दे एव सवितर्वर्षिष्ठैः सोमधामाभिः अग्ने दक्षैः पुनीहिनः पुनन्तु मान्दे एव जनाः पुनन्तु वसावोधिजा विश्वे देवाः पुनीतमा जाता वेदः पुनीहि मा प्रप्यायस्व प्रस्यन्दस्व सोम विश्वे एभिरंशुभिः देवेभ्य उत्तमम् हविः उपप्रियम् पनिप्नतञ्युवानमाहुति वृधम्
अगन्मभिभ्रातो नमः अलायस्य परशुर्नानाशतमापावस्मदेव सोम आखुञ्चि देवदेव सोम यः पावमानीरध्येत्युषिभिः सम्भृतं रसम् सर्वं सपूतमश्नाति स्वधितं मा तरिष्वाना पावमानीर्यो अध्येत्युषिभिः सम्भृतं रसम् तस्मै सरस्वती दुहे क्षीरं सर्पिर्मधूदकम् पावमानी स्वस्त्यजानी सुदुघा हि घृतश्च्युताः ऋषिभिः सम्भृतो रसो ब्राह्मणेष्वमृतम् हितम् पावमानीर्दिशन्तु न इमल्लोकमथो अमुम् रामान् समर्थयन्तु नो देवैः समाहिताः येन देवाः पवित्रेणात्मानम् पुनते सदा तेन सहस्राधारेण पावमान्यः पूनन्तु माम् प्राजापत्यम् पवित्रम् शतोद्यावम् हिरण्मयम् तेन ब्रह्मविदो वयम् पूतम् ब्रह्मा पुनीमहे इन्द्रः पुनीति सह मा पुनातु सोमस्वस्त्या वरुणः समीच्या यमो राजा प्रमृणाभिः पुनातु मा जातवेदा मूर्जयन्त्या पुनातु ऋषजस्तु तपस्ते पुः सर्वे स्वर्गजिगीषावः तपन्तस्तपसोऽग्रेण पावमानीरुचो ब्रूवन् यन्मे गर्भे वसातः पापमुग्रञ्जायमानस्याच किञ्चिदन्यत् जातस्याच यच्चापि च वर्धातो मे तत्त्वावमानीभिरहम् पूनामि मातापित्रोर्यन्न कृतम् वचो मे यत्स्था वरम् जङ्गमामा बभूव विश्वस्य तत्प्राहृषितम् वचो मे तत्त्वावमानीभिरहम् पूनामि गोघ्नात्तस्कारत्वात् स्त्रीबाधाद्यच्च किल्पेशम् पापकम् च चराणेभ्यस्तत्त्वावमानीभिरहम् पूनामि ब्रह्मावधात् सुरापानात् स्वर्णस्तेजात् वृषाधिगमनमैथुनसङ्गमात् गुरोर्दाराधिगमानाच्च तत्त्वावमानीभिरहम् पूनामि बालघ्नान्मातृपितृवधात् भूमितस्करात् सर्ववर्णगमनमैथुनसङ्गमात् पापेभ्यश्च प्रतिग्राहात् सद्यः प्रहरति सर्वदुष्कृतम् तत्त्वावमानीभिरहम् पूनामि क्रयविक्रयाद्यो निदोषात् भक्षाद्भोज्यात् प्रतिग्राहात् असम्भोजनाच्चापि नृशम् सन्तत्त्वावमानीभिरहम् पूनामि दुर्यष्टम् दुराधीतम् पापम् यच्चाज्ञानतो कृतम् अयाचिताश्च संयाज्यास्तत्त्वावमानीभिरहम् पूनामि अमन्त्रमन्नै यत्किञ्चिद्धूयते च हुताशाने संवत्सरकृतम् पापम् तत्त्वावमानीभिरहम् पूनामि ऋतस्य यो नायो मृतस्य धाम विश्वा देवेभ्यः पुण्यागन्धाः तान आपः प्रवहन्तु पापम् शुद्धा गच्छामि सुकृतामुलोकम् तत्त्वावमानीभिरहम् पूनामि पावमानी स्वस्त्यजानीर्याभिर्गच्छति नान्दनम्
पुण्यांश्च भक्षान् भक्षयत्यमृतत्वञ्च गच्छति पावमानेः पितॄन् देवान् ध्यायेद्यश्च सरस्वतीम् पितॄंस्तस्योपावर्तेत क्षीरम् सर्पिर्मधूदकम् पावमानम् परम् ब्रह्मशुक्रम् ज्योतिः सनातानम् ऋषींस्तस्योपातिष्ठेत क्षीरम् सर्पिर्मधूदकम् पावमानम् परम् ब्रह्म ये पठन्ति मनीषिणः सप्तजन्म भवेत् विप्रोधनाढ्यो वेदपारागः दशोत्तराण्यृचांश्चैव पावमानीशतानि षट् एतज्जुह्वञ्जपेन्मन्त्रम् घोरमृत्युभयम् हारेत् एतत्पुण्यम् पापहरम् रोगमृत्युभयापाहम् पठताम् शृण्वताम् चैव ददाति परमाङ्गातिम् शतधा आरमुत्समक्षीयमाणम् विपश्चितम् पितरम् वक्त्वानाम् मेळिम् मदन्तम् पित्रोरुपस्थेतम् रोदसी पिपृतम् सत्यवाचम् रुचो अक्षरे परमे व्यो मन्यस्मिन् देवा अधिविश्वे निषेदुः यस्तन्न वेद किमृचाकारिष्यति य इत्तद्विदुस्त इमे समासते